ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। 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 ॐ ह्रां ह्रीं ह्रौं
नमः। ॐ ग्रां ग्रीं ग्रौं सः गुरुवे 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 नमः।
ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं
ॐ ग्रां ग्रीं ग्रौं सः गुरुवे नमः। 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 ॐ ग्रां ग्रीं ग्रौं सः गुरुवे नमः।
सः गुरुवे नमः। ॐ ग्रां ग्रीं ग्रौं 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 सः गुरुवे नमः। ॐ ग्रां ग्रीं ग्रौं
सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं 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 सः
ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। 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 ॐ ह्रां ह्रीं